करातमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासि लोकरक्षकम् अनायकैकनायकं विनाशि देवदैत्यकं सदाशुभाशुनाशकम् विनायकम् नवोदितार्कपास्वरं नमल् सुरारि निर्जरं नकादिपापदुद्धरम् सुरेश्वरं निधीश्वरं ग्रजेश्वरं गणेश्वरं महेश्वरं तमाश्रये कराकर समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरे तरोधरं वरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्जनार्तिमार्जनं चिरन्दनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारिणं भजे पुराणवारणम् नितान्दकान्दि दन्दकान्द मन्दकान्दकात्मजम् अचिन्द्यरूपमन्दहीनमन्दराय क्रन्दनं हृदन्दरे निरन्तरं वसन्दमेव योगिनां तमेकदन्दमेकमेव चिन्तयामि सन्दकम् महागणेशपञ्चरत्नमादरेण योन्वहं प्रजल्पदि प्रभातके कृदि स्मरन् गणेश्वरम् अरोगदामदोषतं सुहासितिं सुपुत्रतां समाधिरायुरस्तभूरि प्रत्युपैदिशोचिराय